वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल्मङ्गा पद्मनाभप्रिया अलमेल्मङ्गा पद्मोद्भवा पाहि अलमेल्मङ्गा पद्मालया पाहि अलमेल्मङ्गा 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 पाहि हरिप्रिये अलमेल्मङ्गा ఓం నమో భగవత్యై దివ్యసుందర విగ్రహాయై నమో నమో నమః. శుభోదయం. శుభాన్ని అందించేటువంటి శ్రీ క్రోధినామ సంవత్సరం దక్షిణాయనం హేమంత ఋతువు మార్గశిర మాసం దాటి చక్కగా పుష్యమాసం నడుస్తూ ఉండగా శుక్లపక్షంలో చక్కగా షష్ఠీ తిథిపూర్వకంగా సాగుతున్నటువంటి అందమైన ఆదివారం నాడు అదిగో అద్భుతమైన మంత్రమూర్తి మాతృవాత్సల్యమూర్తిగా ప్రకాశించేటువంటి శ్రీమతి పద్మావతి దివ్యమూర్తి తమ యొక్క నిత్య తిరుకల్యాణోత్సవ విశేషాన్ని తిరుచుకనూరు దివ్యక్షేత్రంలో చక్కగా నిర్వహించుకుంటూ ఉన్నటువంటి శుభక్షణాలు. మాతృమూర్తి యొక్క ఆశీస్సులు అందుకోవడానికై అనేక ప్రాంతాల నుంచి కదిలి వచ్చి అలవోకగా అమ్మవారి దివ్య దర్శనాన్ని చేస్తూ అమ్మవారి పక్కనే అద్భుతమైన స్వరూపంతో ఉన్నటువంటి అఖిలాండకోటి బ్రహ్మాండ నాయకుడు అద్భుత స్వరూపుడైనటువంటి సౌందర్య వాత్సల్యమూర్తిగా ప్రకాశించేటువంటి ఆ భగవానుడు సప్తగిరి సుందర సార్వభౌముని యొక్క దివ్య స్వరూపాన్ని సమస్త భక్తులు కూడా దర్శిస్తూ ఆ దేవదేవుని యొక్క దివ్యమైనటువంటి అనుగ్రహాన్ని కోరుతూ అదిగో సమస్త భక్తులు భక్త సంకల్పపూర్వకంగా స్వామివారి అమ్మవారి కళ్యాణంలో పాల్గొంటున్న శుభక్షణాలు. వందే వందారు మందారమిందిరానంద కందళం అమందానంద సందోహ బంధురం సింధురాననం. దర్శిద్దాం, అమ్మవారి అనుగ్రహం పొందుదాం. గోవింద. వాతః ప్రాణేనే శిరోమయో భూః యా వా పృథివీ పయసా పయోభిః ఋతావరీ యజ్ఞయేమా పునీతాం బృహద్భిः సవితస్త్రిభిः పరిశిష్టైర్దేవమన్మభిः అగ్నే దక్షైః పునాహిమా येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः सम्भृतगं रसं सर्वगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघाहि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा
तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोऽद्यामगं हिरण्मयम् तेन ब्रह्मविदो वयं भूतं ब्रह्म पुणीमहे इन्द्रः सुनीते सोमः स्वस्त्या वरुणः समीच्य यमो राजा प्रवृणाभिः पुनातु मां जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। जानः प्रथमं मनः तत्त्वाय सविता धियाः अग्निर्ज्योतिर्निचाय पृथिव्या अध्या भारत युक्तेन मनसा वयं देवस्य सवितुस्सवे स्वर्गे याय शक्त्याः युक्त्वाय सविता देवान् स्वाहर्यता धिया दिवम् बृहज्योतिः करिष्यतः सविता प्रसोपादितान् युञ्जते मन उत युञ्जते धियो विप्रा विप्रस्य बृहतो विपश्चिताः होत्रा देवयुना विदेकयन्महे देवस्य सवितुः परिष्टुतिः इजेवं ब्रह्मा पूर्व्यन्नमोभिर्विश्लोक एतपथ्येव सूरेः शृण्वन्तु विश्वे अमृतस्य पुत्रा आयुधामानि दिव्यानि तस्थुः यस्य प्रयाणमन्वन्ययद्युर्देवा देवस्य महिमा नमोजसा कः पार्थिवानि विममे स यता सोरजा अग्नसि देवस्य विता माहित्वना एव सवितः प्रसोभयज्ञं प्रसोभयज्ञपातिं भगाय दिव्यो गन्धर्वः केतपोः केदन्नः पुनातु वाचस्पतिर्वाचन्न स्वदतु इमन्नोः देवसवितर्यज्ञं प्रणय देवो व्यज्ञ सख्यविदज्ञ सत्राजितं धनजितज्ञ स्वर्जितं प्रजास्तोमज्ञ समर्धय गायत्र न रथन्तरं बृहद्गायत्र वर्तने स्वाहा देवस्य त्वा सवितुः प्रासावेश्विनोर् बाहुभ्यां वोष्णाहस्ताभ्याम् आददेगायत्रेण छन्दसाङ्गिरस्वत्पृथिव्या सदस्थादग्निं पोरेष्य मङ्गिरस्वदाभारा श्रेष्ठोभेण छन्दसाङ्गिरस्वत् अभ्रेरसि नार्यसि त्वया वयमग्निज्ञसाख्यं खणितुं सधस्थ आजागतेन छन्दसाङ्गिरस्वत् हस्त आधाय सविता बिभ्रदभृग् हिरण्यये अग्निर्ज्योतिर्निचाय पृथिव्या अध्या भारदानुष्टुभेन छन्दसाङ्गिरस्वत् प्रतोर्तं वाजिन्नाद्रवरिष्ठमनुसम्पतं दिवि ते जन्म परममन्तरिक्षे तव नाभिः पृथिव्यामधियो निरित् युञ्जाथाग्निरासभैवमस्मिन् यामे वृषन्वसो अग्निं भरन्तमस्मयुं
योगे योगे तवस्तरं वाजे वाजे हवामहे सखाय इन्द्रमूतये प्रतोर्वण्यह्यवक्रामन्नसस्ते रुद्रस्य गणपत्यं मयो भूरेः पूर्वन्तरिक्षं वेः स्वस्ति ज्योतिरभयानि कृण्वन् ओष्णासयुजाः सह पृथिव्या सुदस्थादग्निं पोरेष्यमङ्गिरस्वदाभरा अग्निं पोरेष्यमङ्गिरस्वदच्छेमोऽग्निं पोरेष्यमङ्गिरस्वद्भारिष्यामः अन्वग्निरुषासामग्रामख्यदन्वहानि प्रथमो जातवेदाः अनुसूर्यस्य पुरुत्रा च रश्मेननुद्यावाः पृथिवे आततन्था आगत्या वाज्यध्वानग् सर्वामृधो विदोनुते अग्निग्सधस्थे महति चक्षुषा निचेकेशते आक्रम्य वाजिन् पृथिवीमग्निमिच्छरुचा त्वं भूमेः हृत्वाय न ब्रूहि यतक्षणे मतं वयं यौस्तेः पृष्ठं पृथिवे सधस्थमात्मान्तरिक्षज्ञ समुद्रो योनिः विख्याय चक्षुषा त्वमभितिष्ठपृतन्यतः उत्क्राममहते सौभागायास्मादास्थानाद्रविनोदा वाहजन् पयज्ञस्यामसुमतो पृथिव्या अग्निङ्खणं त उपस्थे अस्याः उदक्रमे द्रविणोदा वाज्यर्वाकश्वलोकज्ञसुकृतं पृथिव्याम् ततः खणेम सुप्रदेहगमग्निस्वरोहाण अधिनाकमुत्तमम् आत्वा जिघर्मि मनसा घृतेन प्रतीक्षयन्तं भुवनानि विश्वा पृथुन्ते रश्चावयसा बृहन्तं व्यचेष्टमन्नैरभस दृशानम् आविश्वतः प्रत्यञ्जन्जिघर्म्य रक्षसा मनसा तज्जोषेतां मर्यस्रे स्पृहयत्वर्णो अग्निर्नाभिमर्षेः तन्वाजर्भोरानः परिवाजापतिः कविरग्निर्हव्यान्यक्रमेत् दाधद्रत्नानि दासुषेः परित्वाग्निपुरं वयं विप्रज्ञसहस्य धीमहि दृशत्वार्णं दिवे दिवे भेत्तारं भङ्गुरावतां त्वमग्नेद्विभिस्त्वमासु सूक्ष्मनिस्त्वमद्भ्यस्त्वमश्मानस्परे त्वं वनेभ्यस्त्वमोषधेभ्यस्त्वं नृणान्नृपते जायसे शुचेः देवस्य त्वा सवितुः प्रासावेश्विनोर्बाहुभ्यां पोष्णाहस्ताभ्यां पृथिव्या सदस्थादग्निं पोरेष्यमङ्गिरस्वत्खनामि ज्योतिष्मन्दं वाग्नेसुप्रदेहगमजस्रेण भानुना देद्यतम् शिवं प्रजाभ्यो हिग्सन्तं पृथिव्या सदस्थादग्निं पोरेष्यमङ्गिरस्वत्खनामः अपां पृष्ठमसि योनिरग्नः समुद्रमभितः पिण्डमानं वर्धमानो महा आच पुष्कर दिवो मात्रयवरिम्ना प्राधस्व शर्मजस्थो वर्मजस्थो छद्रे बहुल्ये उभे यजस्वते संवासाधां भृतमग्निं पोरेष्यं संवासाधाग्नस्वर्पिदाः समेचे उरसात्मना
अग्निमन्तर्भारिष्यन्ते ज्योतिष्मन्तमजस्रमित् पुरेष्यासि विश्वभारा अथर्वा त्वा प्रथमो निरामन्थदग्ने त्वामग्ने पुष्करादध्यथर्वा निरामन्थदा ऊर्ध्वो विश्वस्य वाघताः भुवो यज्ञस्वरजसश्च नेता यत्रानियुद्भ्यः सचसे शिवाभिः दिव्यमूर्धानं ददिशे स्वर्षाज्जिह्वामग्ने चकृषे हव्यवाहम् अभोः अपां पृष्ठमसि योनिरग्नः समुद्रमभितः पिन्वमानं वर्धमान महा आचपुष्कर दिवमात्राय वरिम्ना प्रथस्व शर्म च स्थो वर्म च स्थो छद्र बहुले उभे यचस्वते संवासाधां भृतमग्निं बोरेष्यम् संवासाधाग्नस्वर्विदाः समेचे उरसात्मना अग्निमन्तर्भारिष्यन्ते ज्योतिष्मन्तमजस्रमित् पुरेष्योऽसि विश्वभारा अथर्वा त्वा प्रथमो निरामन्थदग्ने त्वामग्ने पुष्करादध्यथर्वा निरामन्थदा मूर्ध्नो विश्वस्य वाघताः भुवो यज्ञस्य रजसश्च नेता यत्रानियुद्भ्यः सचसे शिवाभिः दिव्यमूर्धानं ददिशे स्वर्षा जिह्वामग्ने चकृषे हव्यवाहम् तमोत्वादध्यङ्घृषपुत्र येधे अथर्वणः वृत्रहणं पुरन्दरं तमोत्वापाध्यो वृषा समेधे दस्युहन्तमम् धनञ्जयग्रणे रणे सेदाहोतस्वो लोके चेकित्वान् साधया यज्ञज्ञ सोकृतस्य योनोः एवावेर्देवान् हविषाय जास्यग्ने बृहद्यजमाने पयोदाः निहोता होतृषदने विदानस्त्वेषो दे दिवां आसदत्सुदक्षाः अदव्रतप्रमदर्वसिष्ठः सहस्रम्भरस्वचे जिह्वो अग्निः सग्नसेदस्वमहां असिशोचस्व देववीतमः मेधो ममग्ने अरुषं मे येभ्यसृज प्रशस्तदर्शतम् अपो देवेरुपसृज मधुमतिर्यक्ष्माय प्रजाभ्यः तासामास्तानादुज्जेहतामोषदयस्वपिप्पलाः सन्देह वायुर्मातरेष्वाः दधातोत्तानाय हृदयं यद्विकस्तं यो देवानाञ्चरस्य प्राणथेन कस्मै देववषाळस्तुतुभ्यम् सुजातो ज्योतिषा सह शर्म परोधमास दत्स्वाहा वासो अग्न विश्वरोपज्ञ संयस्व विभावसो उदो तिष्ठस्वध्वरावाणो देव्या धिया दृशे च भासा बृहतासो शुक्वनिराज्ञेयाहि सुशस्तिभिः ऊर्ध्व ओषुण ऊतये तिष्ठा देवो न सविता ऊर्ध्ववाजस्य सनिता यदञ्जभर्वाघद्भर्विह्वया महे स जातो गर्भो असिरोदस्योरग्ने चारुर्विभृत ओषधीषु चित्रस्य शपरितमाग्नस्यक्तोन् प्रमातृभ्यो अधिकनिक्रदद्गोः स्थिरो भववेड्वङ्गाशुर्भववाज्यर्वन् पृथुर्भवसुषदस्त्वमग्ने पुरेशवाहनः
शिवो भव प्रजाभ्यो मानुषेभ्यस्त्वमङ्गिरः माद्यावा पृथिवी अभिषोचेर्मान्तरिक्षं मा वनस्पतीन् प्रैतो वाजे कणिक्रदन्नानादद्रासा भस्पत्वा भरन्नग्निम्बोरेष्यं पाद्यायोषः पुरा वृषाग्निं वृषाणं भरन्नपाङ्गर्भग्समुद्रियम् अग्न आयाहि वीतये ऋतज्ञ सत्यमग्निम्बोरेष्यमङ्गिरस्वद्भरामः ओषधय प्रतेमोदध्वमग्निमेतज्ञ शिवमायन्दमभ्यत्र युष्माः यश्चन् विश्वा अनिरा अमे वा निषेदन्नो अपादुर्मतिञ्जाहि ओषधय प्रते गृह्णेत पुष्पावते सुपिः फलाः अयं वो गर्भाऋत्य प्रत्रज्ञ सधस्थमासदते विपाजसा पृथुना शोषोचानो बाधस्वद्भिषो रक्षसो अमेवोः सुशर्मणो बृहतः शर्म निश्यामग्नरहग्न स्वहवस्य प्रणेतौ आपोहिष्ठामयो भुवस्तान ऊर्जदधातना महेरणाय चक्षसे यो वशिवत मोरसस्तस्य भाजयते खनः उशतिरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा आपो जनयधा जनः मित्रः सज्ञसृज्या पृथिवीं भूमिं ज्योतिषा सह सुजातं जातवेदसमयक्ष्माय त्वा सज्ञसृजामि प्रजाभ्यः रुद्रा सज्ञसृज्या पृथिवीं बृहज्योतिः समेधिरे तेषां भानुरजस्रयुच्छुक्रो देवेषु रोचते सज्ञसृष्टां वसोभिरुद्रैर्भिरे कर्मण्यां मृदम् हस्ताभ्यां मृद्वें कृत्वा सिनेवाले कृणोतु ताम् सिनेवाले शोकपर्दासु कुरीरासोपसा साधुभ्यामदिते मह्योघां दधातु हस्तयोः उघां कृणोतु शक्त्या बाहुभ्यामदिदर्धिया माता पुत्रं यथोपस्थे साग्निम्बे भर्तुगर्भ मखस्य शिरो शिवसवस्त्वा कृण्वन्तु गायत्रेण छन्दसाङ्गिरस्वध्रुवासे पृथिव्यासे धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवेर्यज्ञ सजातान्यजमानाय रुद्रास्त्वाः कृण्वन्तोत्रेष्टोभेन छन्दसाङ्गिरस्वध्रुवास्यन्तरिक्षमसि धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवेर्यज्ञ सजातान्यजमानाय आदित्यास्त्वाः कृण्वन्तु जागतेन छन्दसाङ्गिरस्वध्रुवासि द्यौरासि धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवेर्यज्ञ सजातान्यजमानाय विश्वे त्वा देवा वैश्वानराः कृण्वन्त्वानुष्टुभेन छन्दसाङ्गिरस्वध्रुवासि दिशोऽसि धारयामय प्रजाज्ञराय स्पोषं गौपत्यज्ञ सुवेर्यज्ञ सजातान्यजमानाय आदित्यैरास्नास्य देतिष्ठबिलं गृह्णातु कृत्वा यसामहे मुखां मृण्मये योनिमग्नये पुत्रेभ्यः प्रायच्छददिति श्रपयानिति
वसवस्त्वाधूपयन्तो गायत्रेण छन्दसाङ्गिरस्वद्रुद्रास्त्वा धूपयन्तो त्रेष्टोभेन छन्दसाङ्गिरस्वत् आदित्यास्त्वा धूपयन्तो जागतेन छन्दसाङ्गिरस्वत् विश्वे त्वा देवा वैश्वानरा धूपयन्त्वानुष्टुभेन छन्दसाङ्गिरस्वत् इन्द्रस्त्वाधूपयतु वरुणस्त्वाधूपयतु विष्णुस्त्वाधूपयतु अधिदृष्ट्वा देवे विश्वदेव्यावती पृथिव्या सदस्थे अङ्गिरस्वत्खानत्ववटा देवानां त्वा पत्नीर्देवीर्विश्वदेव्यावती पृथिव्या सदस्थे अङ्गिरस्वद्धदतोघ्ये धिषणास्त्वा देवेर्विश्वदेव्यावती पृथिव्या सदस्थे अङ्गिरस्वदभिन्ददामुखे वरोत्रेष्ट्वा देवेर्विश्वदेव्यावती पृथिव्या सदस्थे अङ्गिरस्वच्छ्रापयन्तोघ्ये गुणास्त्वा देवेर्विश्वदेव्यावती पृथिव्या सदस्थे अङ्गिरस्वत्पचन्तोघ्ये जनायस्त्वाच्छिन्नपत्रा देवेर्विश्वदेव्यावती पृथिव्या सदस्थे अङ्गिरस्वत्पचन्तोघ्ये मित्रस्य दर्शने धृतो वो देवस्य सानसि द्युम्नं चित्रश्रवस्तमं देवस्त्वा सवितो त्वा पतुसुपाणिस्वं गुरिस्व बाहुरुतशक्त्या अव्याधमाना पृथिव्यामासादिश आपृणाम् उग्धाय बृहते भवोदो तिष्ठध्रुवात्वम् त्रैतान्त उघां परे दधाम्यभित्या येषामाभेदि वसवस्त्वाच्छृन्दन्तु गायत्रेण छन्दसाङ्गिरस्वद्रुद्रास्त्वाच्छृन्दन्तु श्रेष्ठोभेन छन्दसाङ्गिरस्वत् आदित्यास्त्वाच्छृन्दन्तु जागतेन छन्दसाङ्गिरस्वत् विश्वे त्वा देवा वैश्वानरा आच्छन्दन्त्वानुष्टुभेन छन्दसाङ्गिरस्वत् आगोतिमग्नं प्रयुजज्ञस्वाहा मनो मेधामग्नं प्रयुजज्ञस्वाहा चित्तं विज्ञातमग्नं प्रयुजज्ञस्वाहा वाचो विधृतिमग्नं प्रयुजज्ञस्वाहा प्रजापतये मनवे स्वाहाग्नये वैश्वानराय स्वाहा विश्वो देवस्य नेतुर्मर्तो पुरेतसख्यं विश्वो राययेषोऽध्यद्यं नम्रणेत पुष्यसे स्वाहा मासु बिद्धा मासु ऋषोऽम्बाधृष्णवीरयस्वसु अग्न्यश्चेदङ्कारिष्यथः दृग्नाः स्वदेव पृथिवी स्वस्तय असुरे माया स्वधया कृतासि युष्टं देवेभ्य इदमस्तु हव्यमरिष्टात्वमुदीहि यज्ञ अस्मिन् उन्न सर्पिरासुते प्रत्नो होतापरेण्यः सहसस्पुत्रो अद्भुतः परस्य अधे संवतो वरां अभ्यातारा तत्राहमस्मि तां अवा परमस्य अपरावतो रोहितश्वयहागहि पुरेष्य परप्रियज्ञे त्वं तारामृधः यदग्ने कानि कानि च दाते दारोणि दध्मसि सर्वं तदस्कुते घृतं तज्जोषस्वयवेष्ट्या यदत्योपजिह्विका यद्वम्रो अतिसर्पते सर्वं तदस्तुते घृतं तज्जोषस्वयवेष्ट्या
अहरहरप्रायावं भरन्तोऽश्वाय वतिष्ठते घासमस्मै रायस्पोषेण समिषामदन्तोऽग्ने माते प्रतिवेशारिषामा नाभा पृथिव्याः समिधाने अग्नौ रायस्पोषाय सुप्रजास्त्वाय सुवेयाय मामो देवता सचन्ताम् अपां पृष्ठमसि योनिरग्नः समुद्रमभितः संददन्तु श्रीगुरुभ्यो नमः। हरिः ॐ। वै यज्ञायुधानीति यज्ञ आयुधानि यज्ञम् एव अवेति रुन्धे अथो इति एतत् वै यज्ञस्य रूपं रूपेण एव यज्ञम् अवेति रुन्धे अवभृथ इत्यवभृथः च मे स्वगाकार इति स्वगाकारः च मे इति आह स्वगाकृत्या इति स्वगाकृत्यै अग्निः च मे घर्मः च मे इति आह एतत् वै ब्रह्मवर्चसस्येति ब्रह्मवर्चसस्य रूपं रूपेण एव ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवेति रुन्धे ऋक् च मे साम च मे इति आह। एतत् वै पशूनां रूपं रूपेण एव पशून् अवेति रुन्धे कल्पान् जुहोति अक्लुप्तस्य क्लुप्त्यै युग्मदयुजे इति युग्मत् अयुजे जुहोति मिथुनत्वायेति मिथुनत्वाय उत्तरावती इत्युत्तरावती भवतः अभिक्रान्त्या इत्यभिक्रान्त्यै एका च मे तिस्रः च मे इति आह। देवछन्दसमिति देवछन्दसं वै एका च तिस्रः च मनुष्यछन्दसमिति मनुष्यछन्दसं चतस्रः च अष्टौ च देवछन्दसमिति देवछन्दसं च एव मनुष्यछन्दसमिति मनुष्यछन्दसं च अवेति रुन्धे एति त्रयस्त्रिगंशत इति त्रयः त्रिगंशतः जुहोति त्रयस्त्रिगंशदिति त्रयः त्रिगंशत् वै देवता आह एव अवेति रुन्धे एति अष्टाचत्वारिगंशत इत्यष्टाचत्वारिगंशतः जुहोति अष्टाचत्वारिगंशदक्षरेत्यष्टाचत्वारिगंशत् अक्षरा जगति जागताः पशवः जगत्या एव अस्मै पशून् अवेति रुन्धे एवाजः च प्रसव इति प्रासवः च इति द्वादशं जुहोति द्वादशामासा आह संवत्सर इति संवत्सरः संवत्सर इति संवत्सरे एव प्रतीति तिष्ठति अग्निः देवेभ्यः अपेति अक्रामत् भागधेयमिति भागाधेयम् इच्छमानः तं देवाः अब्रुवन् उपेति नः एति वर्तस्वाहव्यं नः वः इति सः अब्रवीत् परं वृणै मह्यम् एव वाजप्रसवीयमिति वाजप्रसवीयं जुहवन् इति तस्मात् अग्नये वाजप्रसवीयमिति वाजप्रसवीयं जुह्वति यत् वाजप्रसवीयमिति वाजप्रसवीयं जुहोति अग्निम् एव तत् भागधेयेनेति भागधेयेन समिति अर्धयति अथो इति अभिषेक इत्यभिषेकः एव अस्यासः चतुर्दशभिरिति चतुर्दशभिः जुहोति सप्त ग्राम्याः ओषधयः सप्त आरण्याः उभयीषाम् अवरुद्ध्या इत्यवरुद्ध्यै अन्नस्यान्नस्येत्यन्नस्य अन्नस्य जुहोति अन्नस्यान्नस्येत्यन्नस्य अन्नस्य अवरुद्ध्या इत्यवरुद्ध्यै औदुम्बरेण स्रुवेण जुहोति ऊर्क् वै उदुम्बरः ऊर्क् अन्नम् ऊर्जा एव अस्मै ऊर्जम् अन्नम् अवेति रुन्धे अग्निः वै देवानाम् अभिषिक्त इत्यभिषिक्तः अग्निचिदित्यग्निचित् मनुष्याणाम् तस्मात् अग्निचिदित्यग्निचित् वर्षत् न धावेत् अवरुद्धमित्यवरुद्धं हि अस्या अन्नम् इव खलु वै
वर्षं यत् धावेत् अन्नाद्यादित्यन्न अद्यात् धावेत् उपावर्तेतेत्युपा आवर्तेत अन्नाद्यमित्यन्न अद्यम् एव अभीति उपावर्तत इत्युपा आवर्तते नक्तोषासा इति कृष्णायै श्वेतवत्साय इति श्वेतवत्सायै पयसा जुहोति अह्ना एव अस्मै रात्रिं प्रेति दापयति रात्र्या अहः अहोरात्रे इत्यहः रात्रे एव अस्मै प्रत्यय इति कामम् अन्नाद्यमित्यन्न अद्यं दुहाते इति राष्ट्रभृत इति राष्ट्रभृतः जुहोति राष्ट्रम् एव अवेति रुन्धे षट्भिरिति षट्भिः जुहोति षट् वै ऋतवः ऋतुषु एव प्रतीति तिष्ठति भुवनस्यापते इति रथमुख इति रथमुखे पञ्च आहुतिरित्याहुतिः जुहोति वज्रः वै रथः वज्रेण एव दिशः अभीति जयति अग्निचितमित्यग्निचितं ह वै अमुष्मिन् लोके वातः अभीति पवते वातनामानीति वातनामानि जुहोति अभीति एव एनम् अमुष्मिन् लोके वातः पवते त्रीणि जुहोति त्रयः इमे लोकाः एभ्यः एव लोकेभ्यः वातम् अवेति रुन्धे समुद्रः असीनभस्वान् इति आह एतत् वै वातस्य रूपम् रूपेण एव वातम् अवेति रुन्धे अञ्जलिना जुहोति न हि एतेषाम् अन्यथा आहुतिरित्याहुतिः अवकल्पत इत्यवकल्पते सुवर्गायेति सुवहागाय वै लोकाय देवरथ इति देवरथः युज्यते यत्राकूतायेति यत्र आकूताय मनुष्यरथ इति मनुष्यरथः एषः खलु वै देवरथ इति देवरथः यत् अग्निः अग्निं युनज्मि शवसा घृतेन इति आह युनक्ति एव एनं सः एनं युक्तः सुवर्गमिति सुवहागं लोकम् अभीति वहति यत् सर्वाभिः पञ्चभिरिति पञ्चाभिः युञ्ज्यात् युक्तः अस्य अग्निः प्रच्युत इति प्रच्युतः स्यात् अप्रतिष्ठिता इत्यप्रतिष्ठिताः आहुतय इत्याहुतयः स्युः अप्रतिष्ठिता इत्यप्रतिष्ठिताः स्तोमा आह अप्रतिष्ठितानीत्यप्रतिष्ठितानि उक्थानि तिसृभिरिति तिसृभिः प्रातः सवन इति प्रातः सवने अभीति मृषति त्रिवृदिति त्रिवृत् वै अग्निः यावान् एव अग्निः तं युनक्ति यथा अनसि युक्ते आधीयत इत्याधीयते एवम् एव तत् प्रतीति आहुतय इत्याहुतयः तिष्ठन्ति प्रतीति स्तोमा आह प्रतीति उक्थानि यज्ञायज्ञियस्य स्तोत्रे द्वाभ्याम् अभीति मृषति एतावान् वै यज्ञः यावान् अग्निष्टोम इत्यग्नि स्तोमः भूमा तु वै अस्य अतः ऊर्ध्वः क्रियते यावान् एव यज्ञः तम् अन्ततः अन्वारोहतीत्यनु आरोहति द्वाभ्याम् प्रतिष्ठित्य इति प्रतिष्ठित्यै एकया अप्रस्तुतमित्यप्रस्तुतं भवति अथ अभीति मृषति उपेति एनम् उत्तर इत्युत्तरः यज्ञः नमति अथो इति सन्तत्या इति सन्तत्यै प्रेति वै एषः अस्मात् शवते यः अनिष्टे आहुति प्रतीति आहुतय इत्याहुतयः तिष्ठन्ति न यज्ञः परा भवतीति परा भवति न यजमानः अष्टौ उपेति दधाति अष्टाक्षरेत्यष्टा गायत्रेण एव एकशा द्वादशा जागतेन छन्दोभिरिति छन्दःभिः एव एनम्
पुनराधेय इति पुनः आधेयः एवं पुनश्चितिरिति पुनः चितिः यः अज्ञाधेयेनेत्यग्नि आधेयेन न इतिमिति न चेतव्या इति रुद्रः वै एषः यत् अग्निः यथा व्याघ्रं सुप्तं बोध्यति तादृक् एव तत् अथो इति खलु इति यथा तेन न आर्धोत् सः चितिं चिनुते ऋद्ध्यै छन्दश्चितमिति छन्दः चितं छिन्वीत पशुकाम इति पशुकामः पशवः वै छन्दागुंसि पशुमानिति पशु एव भवति श्येन चितमिति श्येन चितं छिन्वीत सुवर्गकाम इति सुवर्गकामः श्येनः वै वयसां पतिष्ठः श्येनः एव भूत्वा सुवर्गमिति सुवहागं लोकं पतति कङ्कचितमिति कङ्काचितं छिन्वीत यः कामयेत शीर्षण्वानिति शीर्षण्वान् अमुष्मिन् लोके स्याम् इति शीर्षण्वानिति शीर्षण्वान् एव अमुष्मिन् लोके भवति अलजचितमित्यलजचितं छिन्वीत चतुःसीतमिति चतुःसीतं प्रतिष्ठाकाम इति प्रतिष्ठाकामः चतस्रः दिशः दिक्षु एव प्रतीति तिष्ठति प्रउगचितमिति प्रउगचितं छिन्वीत भ्रातृव्यवानिति भ्रातृव्यवान् प्रेति एव भ्रातृव्यान् नुदते छिन्वीत यः कामयेत प्रेति जातान् भ्रातृव्यान् नुदेय प्रतीति जनिष्यमानान् इति प्रेति एव जातान् भ्रातृव्यान् नुदते प्रतीति जनिष्यमानान् रथचक्रचितमिति रथचक्रचितं छिन्वीत भ्रातृव्यवानिति भ्रातृव्यवान् वज्रः वै रथः वज्रम् एव भ्रातृव्येभ्यः प्रेति हरति द्रोणचितमिति द्रोणचितं छिन्वीत अन्नकाम इत्यन्नकामः द्रोणे वै अन्नं भ्रियते स योनीति सा योनि एव अन्नम् अवेति रुन्धे समूह्यमिति समूह्यं छिन्वीत पशुकाम इति पशुकामः पशुमानिति पशुमान् एव भवति परिचाय्यमिति परिचाय्यं छिन्वीत ग्रामकाम इति ग्रामकामः ग्रामी एव भवति श्मशानचितमिति श्मशानचितं छिन्वीत यः कामयेत पितृलोक इति पितृलोके रुध्नुयाम् इति पितृलोक इति पितृलोके एव रुध्नोति विश्वामित्रजमदग्नि इति विश्वामित्रजमदग्नि वसिष्ठेन अस्पर्धेताम् सः एताः जमदग्निः विहव्या इति विहव्याः अपश्यत् ताः उपेति अधत्ता ताभिः वै सः वसिष्ठस्य इन्द्रियं वीर्यम् अवृङ्क्ता यत् विहव्या इति विहव्याः उपदधातीत्युपादधाति इन्द्रियम् एव ताभिः वीर्यम् यजमानः भ्रातृव्यस्य वृङ्क्ते एहोतुः धिष्णिये उपेति दधाति यजमानायतनमिति यजमान आयतनं वै होता अस्वे एव अस्मै आयतन इत्या आयतने इन्द्रियं वीर्यम् अवेति रुन्धे द्वादश उपेति दधाति द्वादशाक्षरेति द्वादश अक्षर जगति जागताः पशवः जगत्या एव अस्मै पशून् अवेति रुन्धे अष्टावष्टावित्यष्टौ अष्टौ अन्येषु धिष्णियेषु उपेति दधाति अष्टाशफा इत्यष्टाशफाः पशवः पशून् एव अवेति रुन्धे षट् मार्जालीये षट् वै ऋतवः ऋतवः खलु वै
देवाः पितरः ऋतून् एव देवान् पितॄन् प्रीणाति पवस्वावाजसातय इति वाजसातये इति अनुष्टुगित्यनुस्तुक प्रतिपदिति प्रतिपत् भवति तिस्रः अनुष्टुभ इत्यनुस्तुभः चतस्रः गायत्र्यः यत् तिस्रः अनुष्टुभ इत्यनुस्तुभः तस्मात् अश्वः त्रिभिरिति त्रिभिः तिष्ठन् तिष्ठति यत् चतस्रः गायत्र्यः तस्मात् सर्वान् चतुरः पदः प्रतिदधदिति प्रतिदधत् पलायते परमा वै एषा छन्दसां यत् अनुष्टुगित्यनुस्तुक परमः चतुष्टोम इति चतुः स्तोमः स्तोमानां परमः त्रिरात्र इति त्रिरात्रः यज्ञानां परमः अश्वः पशूनां परमेण एव एनं परमतां गमयति एकविगुंशमित्येकविगुंशम् ఓం నమో దివ్యసుందరవిగ్రహాయై నమో నమః మహాలక్ష్మీదేవతాయై నమో నమః కౌసేయపీతవసనాం అరవిందనేత్రం పద్మద్వయాభయవరోద్యత పద్మహస్తాం ఉద్యచ్చతార్కసదృశీం పరమాంకసంస్థాం ధ్యాయేద్విధీశనతపాదయుగాం జనిత్రీం. అదిగో అందమైనటువంటి కళ్యాణ వస్త్రాన్ని చక్కగా ధరించి వెడల్పాటి అంచుతో కూడినటువంటి కళ్యాణ వస్త్రంతో ప్రకాశిస్తున్నటువంటి మాతృమూర్తి, విశాలమైనటువంటి తామరరేకుల వంటి కన్నులతో అందమైనటువంటి రెండు పద్మాలను చక్కగా తన రెండు హస్తపద్మాలలో ధరించి సూర్యుడితో సమానమైన కాంతితో వెలుగుతున్నటువంటిదై సాక్షాత్తు బ్రహ్మాది దేవతల చేత చక్కగా నమస్కరించబడేటువంటి పాదపద్మ ద్వంద్వంతో సగుణ సాకార రూపంతో అమ్మవారు ఒకవైపు ప్రత్యక్షమై పద్మసరోవర సుందరిగా చక్కగా స్వామివారి హృదయాన్ని చూరగొన్నది. స్వామివారి యొక్క సంకల్పానుసారం పాంచరాత్ర ఆగమ విధానాన్ని అనుసరించి కైంకర్య పొరలు అందిస్తున్నటువంటి శక్త్యోపచార భక్త్యోపచారాది విశేషాలను స్వీకరిస్తూ అమ్మవారు అద్భుతమైనటువంటి మాంగళ్య స్వరూపంతో స్వామివారి పాదపద్మ ద్వంద్వాల దగ్గర చక్కగా ప్రత్యక్షమై అద్భుతమైనటువంటి సువర్ణాభరణ విశేషాలతో ప్రకాశవంతమైనటువంటి పరిమళభరితమైన పుష్పహార శోభిత అయి చక్కగా అనేక విధాలైనటువంటి ఆరాధనా విశేషాలు సేవలను అందుకుంటున్నటువంటిదై అమ్మవారు. అదిగో స్వామివారు చిరునవ్వులతో ఆశీర్వదిస్తుండగా అద్భుతమైనటువంటి మూర్తిమంతమైన స్వరూపంతో అదిగో శ్రేష్టమైనటువంటి పాదపద్మ ద్వంద్వంతో ప్రకాశించే భగవానుని యొక్క పాదపద్మాల దగ్గర చక్కని మాంగళ్య స్వరూపంతో అమ్మవారు సేవా విశేషాలను స్వీకరిస్తూ ఉన్నారు. భగవానుని యొక్క సంకల్పానుసారం సాంబ్రాణి పరిమళాలతో కూడినటువంటి సేవా విశేషాలను స్వీకరించి అమ్మవారు ఘృత నీరాజనాది విశేషాలను అందుకున్నారు. చక్కగా అదిగో ఘృత నీరాజనంతో తన యొక్క ఆరాధనను పరిసమాప్తి చేసిన కైంకర్యపరులు స్వామివారి ఆజ్ఞానుసారం అదిగో మాంగళ్యధారణ నిర్వహిస్తూ సమస్త భక్తులకు శుభం సుఖం కలిగేటట్లుగా వేదమంత్రయుతంగా ఆశీర్వాదం జరుగుతుండగా భగవానుడు అదిగో మాంగళ్యధారణ చేస్తున్నారు. మాంగళ్యం తంతునానేనా లోకరక్షణ హేతవే కంఠే బధ్నామి సుభగే సాజీవ శరదశతం అని స్వామివారు మాంగళ్యధారణ చేస్తూ ఆశీర్వదిస్తున్నారు. పద్మావతీ రమణ గోవింద. శ్రేయోపసీయ ఆయత్ సంభూతం భూతం చిత్రః కేతుః ప్రభానాభాన్ సంభాన్ జ్యోతిష్మాగస్తేజస్వానాతపగ్స్తపన్నభితపన్న రోచనో రోచమాన శోభన శోభమాన కళ్యాణ.
శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. సూసకాల పేరంటాండ్లు శోభాన పాడరో సూసకాల పేరంటాండ్లు శోభాన పాడరో మోసపోక ఇట్టే ముహూర్తమడుగరో. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. इति वायुमति श्वेतवती इति श्वेतवती याज्यानुवाक्ये इति याज्या अनुवाक्ये भवतः सतेजस्त्वायेति सतेजः त्वाया हिरण्यगर्भ इति हिरण्यगर्भः समिति अवर्तत अग्रे इति आघारमित्या आघारम् एति घारयति प्रजापतिरिति प्रजापतिः वै हिरण्यगर्भ इति हिरण्यगर्भः प्रजापतेरिति प्रजापतेः अनुरूपत्वायेत्यनुरूपात्वाया सर्पाणि वै एषः रूपाणि पशूनां प्रति एति लभ्यते यत् श्मश्रुणः तत् पुरुषाणां रूपं यत् तूपरः तत् अश्वानां यत् अन्यतो दन्नित्यन्यतः दन् तत् गवां
यत् अव्याः इवाशफाः तत् अवीनां यत् अजः तत् अजानां वायुः वै पशूनां प्रियं धाम यत् वायव्यः भवति एतम् एव एनम् अभीति संजानाना इति संजानानाः पशवः उपेति तिष्ठन्ते वायव्यः कार्याः प्राजापत्या इति प्राजापत्याः इति आहुः यत् वायव्यं कुर्यात् प्रजापतेरिति प्रजापतेः इयात् यत् प्राजापत्यमिति प्राजापत्यं कुर्यात् वायोः इयात् यत् वायव्यः पशुः भवति तेन वायोः न एति यत् प्राजापत्य इति प्राजापत्यः पुरोडाशः भवति तेन प्रजापतेरिति प्रजापतेः न एति यत् द्वादशकपाल इति द्वादशकपालः तेन वैश्वानरात् न एति आज्ञा वैष्णवमित्या आज्ञा वैष्णवम् एकादशकपालमित्येकादशकपालं निरिति पपति दीक्षिष्यमाणः अग्निः सर्वा आह देवता आह विष्णुः यज्ञः देवता आह च एव यज्ञं च एति रभते अग्निः अवमः देवतानां विष्णुः परमः यत् आज्ञा वैष्णवमित्या आज्ञा वैष्णवम् एकादशकपालमित्येकादशकपालं नर्पपतीति निहीवपति देवता आह एव उभयतः परिगृह्येति परिगृह्य यजमानः अवेति रुन्धे पुरोडाशेन वै देवाः अमुष्मिन् लोके आर्धवन् चरुणा अस्मिन् यः कामयेत अमुष्मिन् लोके रुध्नुयाम् इति सः पुरोडाशं कुर्वीत अमुष्मिन् एव लोके रुध्नोति यत् अष्टाकपाल इत्यष्टाकपालः तेन आग्नेयः ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवेशीर्षण्याः प्राणाः प्राणादीक्षान् प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा